जय भारत मातरम नमः तिरंगे। अत्र उपस्थितेभ्यः सर्वेभ्यः मम विनीतः प्रणामः। मम नाम राजवी प्रदीप वासमारे अस्ति। अहं जिनरत्न पब्लिक स्कूल इति विद्यालये अष्टमी कक्षायां पठामि। सर्वप्रथम सर्वेभ्यः स्वातन्त्र्यदिवसस्य हार्दिक शुभकामनाः। अद्य वयं सर्वे अस्माकं भारतदेशस्य 870 स्वातन्त्र्यदिनोत्सवः आचर्यन्तः। भारतस्य स्वातन्त्र्यदिवसस्य भारतस्य प्रमुखः राष्ट्रीयस्य पर्वः अस्ति। 1997-तमस्य वर्षस्य अगस्त मासस्य 15 दिनाङ्के भारतगणराज्यः स्वातन्त्र्यम् अभवतः। अयं दिवसः इतिहासे सुवर्णाक्षरे अंकितः अस्ति। अस्माकं राष्ट्रस्य भारतदेशस्य एकतायाः प्रतीकम् अस्ति। धन्य अस्मि भारतदेशस्य। जय भारत मातरम। धन्यवाद।